या श्वेत पद्मासना little pop, up, up. Little pop, down, down, down. Little pop, in, in. Little pop, out, out, out. Read with me, H-I-J-K-L-M-N. Count the books, we have 10. Count the books, we have 10. O-P-Q-R-S-T-U. I am reading, so are you. I am reading, so are you. V-N-W-X-Y-Z. Give me the books, we have 10. Give me the books, we have 10. Zoom, zoom. We are going to the moon. We are going to the moon. Zoom, zoom, zoom. Zoom, zoom, zoom. We are going very soon. We are going very soon. Zoom, zoom, zoom. Zoom, zoom, zoom. If you want to take a trip, climb aboard my rocket ship. Climb aboard my rocket ship. All join in a circle. We will all dance together. We will all dance together. We will all sit down together. We will all sit down together. We will all be quiet together. We will all be quiet together. We will all clap hands together. We will all clap hands together. Now our singing is through. Now our singing is through. Now our singing is through. Thank you. Everyone and all, I am Sakshi. We are here to announce prize from kids section. We will start from first standard. The topper from first standard is Namrata Kakade in weekly test for mathematics and English subject. To Kapil Gadekar. Please put your hands together for Kapil Gadekar. Please put your hands together for सर थोड़ा इकडं give him big hands. Test is topper is my anchoring partner Yash Munde. Please put your hands together for Yash. Test is Pragati Kalar. Please put your hands together for Pragati. लहान मुलांना प्रोत्साहन देण्याचं जोरदार टाळ्यावरून तुम्ही स्वागत करावं. टाळ्यामध्ये त्यांना कामाने आपल्या विद्यार्थ्यांसाठी टाळ्याने विद्यार्थ्यांना प्रोत्साहन असतं. थोडं सर इकडं बघा. Now prize from sports and other activities. Musical chair winner is Yogesh Gadekar. Please put your hands to the floor. आपल्या
सत्यता येईल हे पाहत असतो. कोणत्याही गोष्टीची सत्यता ओम माते भिक्षाम दे. प्रणाम ब्राह्मण देवता प्रणाम. ओम माते भिक्षाम दे. ओ ब्राह्मण देवता दीर्घायु भव. मम गृहे अहं भोजनं कृतवती. इदानीं त्वं मम गृहे भोजनं कृत्वा एव गच्छतु. कल्याणं भवतु माते कल्याणं भवतु. अहं तव गृहे भोजनम् एव करिष्यामि. अत्र उपविशतु ब्राह्मण देवता अत्र उपविशतु. धन्यवाद माते धन्यवाद. रोटिका स्वीकरोतु ओदनं स्वीकरोतु. अलम माते अलम मम उदरं तृप्तः भवत्. किन्तु भोजनान्ते तक्रं पीबेत् चेत् तद् अमृतम् एव भवतु. ब्राह्मण देवता मम गृहे तु तक्रं नास्ति, किन्तु अहं मम प्रतिवेशिनस्याः घरात् आनयामि. तिष्ठतु क्षणमेव. आनयतु माते आनयतु. आनयतु माते आनयतु. अहम् आनयामि. पार्वती देवी किम् अभवत्? मम शीघ्रं तक्रं ददातु. मम गृहे ब्राह्मण देवता भोजनं कृतवती. एतत् स्वीकरोतु सुखी. एतत् स्वीकरोतु. धन्यवाद. ब्राह्मण देवता तक्रं पिबतु. स्वादिष्टं तक्रं स्वादिष्टं. भवानपि स्वीकरोतु. त्वत्पश्चात् अहं पिबामि. महोदय भवान् पिबतु. पिबतु. एषा महिला दृष्टा. एषा महिला पापी आसीत्. एषा महिलेन मम गुरुवरे तक्रं दत्त्वा मारित्वा. मम गुरुवरे वृत्ता. मम गुरुवरे वृत्ता. जनाः एषा पापी महिला आसीत्. ताडयतु एषां दुष्टां महिलां. मारयतु एषा पापी महिला. ताडयतु. चित्रगुप्तम हे चित्रगुप्तम. ओ महाराज प्रणाम प्रणाम महाराज. चित्रगुप्तम किमर्थम् एषः कोलाहलम्? महाराज अत्र अनर्थम् अभवत्. अनर्थम् किम् अभवत्? चित्रगुप्तम किम् अभवत्? महाराज अत्र एक वृद्धा महिला एकं ब्राह्मणं विषं दत्त्वा मृत्युः अभवत्. अरे रे अनर्थम् अनर्थम्. ब्रह्मवधः देववधः भवति. महाराज एतत् दोषस्य शिक्षा सा महिला निश्चितं ददातु. सत्यं कथयति चित्रगुप्तं सत्यं कथयति. आनयतु सा महिला. आनयामि महाराज आनयामि. चित्रगुप्तं शीघ्रं सा महिला मृत्युदण्ड दीयतु. क्षमा यमराज क्षमा. कः मम अपराधः? त्वया दत्तः तत्र पित्वा ब्राह्मणस्य मृत्युः जायते. किन्तु महाराज अहं तु ब्राह्मणाय केवलं भोजनं दत्तं. तस्य मृत्युः तक्रं पीत्वा अभवत्. तथा मम सखी पार्वती देवी दत्तमासीत्. अहं निर्दोषः अस्मि. अहं निर्दोषः अस्मि. सत्यं कथयति. गच्छतु. चित्रगुप्तम् आनयतु सा पार्वती देवी. आनयामि महाराज आनयामि. किं मम अपराधः अभवत्? त्वया दत्तः तक्रं पीत्वा ब्राह्मणस्य मृत्युः जायते. ततः तक्रं विषयुक्तः आसीत्. एषः भवत्याः दोषः अस्ति. क्षमा महाराज क्षमा. किन्तु मया तु केवलं सत्यं दत्तवती, न तु विषयम्. अहं निर्दोषः अस्मि महाराज निर्दोषः अस्मि. सत्यं कथयति. गच्छतु. धन्यवाद यमराज. चित्रगुप्तम् आनयतु तत्सर्पम्. आनयामि महाराज आनयामि. चित्रगुप्तम्
कथयतु। क्षमा महाराज क्षमा, किंतु अहं तु निर्दोषः अस्मि। कथं निर्दोषः अस्ति कथयतु। महाराज, यदा अहं गच्छामि तदा एकः गरुडः आगत्वा मह्यम् उत्थाय आकाशेन नीतवान्। तदा मम विषं तत्क्रेन पतितम्, अतः अहं निर्दोषः अस्मि। गच्छतु। चित्रगुप्तं किं करणीयम्? महाराज, पश्येत् वेषः सर्पस्य विषेण ब्राह्मणस्य मृत्यु अभवत्। चित्रगुप्तं आनय गरुडाय। आनयामि महाराज, आनयामि। महाराज, अहमपि निर्दोषोऽस्मि। कथं निर्दोषः अस्ति कथयतु। महाराज, एव सर्पः भोजनमस्ति, तद् भक्षित्वा मम जीवनं यापयामि। अस्मिन् दिने मम किमपि अपराधं न करोति महाराज। सत्यं चित्रगुप्तं सत्यं। गच्छतु गच्छतु। सत्यं सत्यं। चित्रगुप्तं किं करणीयम्? महाराज, अहं जानामि महाराज, अहं जानामि। कः दोषः? यः जनः सत्यम् असत्यं न ज्ञात्वा त्यान मृत्युदण्ड दीयतु महाराज। चित्रगुप्तं आनयतु तज्जनानाम्। आनयामि महाराज, आनयामि। क्षमा महाराज, क्षमा क्षमा यमराज, क्षमा। चित्रगुप्तं किं करणीयम्? क्षमा महाराज, क्षमा। क्षमास्तु क्षमास्तु। यमराज की जय हो, यमराज की जय हो। For further announcement, I would like to call Tanvi. Good evening everybody. It's fantastic to be here in this BCC family. Every citizen loves their country. We also love our nation, Mother India. I want to see how much you love India. Okay? I want to. मेजर अभिजीत, तुम्हें बॉर्डर पे आना होगा। जाते हुए लम्हों जरा ठहरो, जरा ठहरो। हम चलते हैं जो ऐसे तो दिल दुश्मन के हिलते हैं। कंधों से मिलते हैं, कंधे कंधों से कदम मिलते हैं। हम चलते हैं जो ऐसे तो दिल दुश्मन के हिलते हैं। अब तो हमें आगे बढ़ते हैं रहना, अब तो हमें साथी है बस इतना ही कहना। अब तो हमें आगे बढ़ते हैं रहना, अब तो हमें साथी है बस इतना ही कहना। अब जो भी है सुनो बस पत्थर है पिघलाना।